ହ୍ୟାଲୋ ହାଏ ନମସ୍କାର ଦର୍ଶକ ବନ୍ଧୁ, ମୁଁ ପିଣ୍ଟୁ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ କରୁଛି ମୋ ୟୁଟ୍ୟୁବ୍ ଚ୍ୟାନେଲ୍ ଦେଶୀ ଗାଁ ଟୋକା ପିଣ୍ଟୁ ଭାଇ ୟୁଟ୍ୟୁବ୍ ଚ୍ୟାନେଲ୍କୁ। ଆପଣମାନଙ୍କୁ ଆଜି ଦେଖେଇବି ଆମ ମା ଗଜଲକ୍ଷ୍ମୀଙ୍କ ଯେଉଁ ପୂଜା ଚାଲିଛି ଆମ ଏ ପଥରଖମ୍ବ ଗାଁରେ। ଆପଣମାନେ ଯଦି ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରିନାହାନ୍ତି, ନିହାତି ଭାବରେ ପ୍ରଥମେ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ ଏବଂ ସେଥିରେ ଥିବା ବେଲ୍ ଆଇକନ୍କୁ ଦବାଇ ଦିଅନ୍ତୁ, ଯାହାଦ୍ୱାରା କି ସମସ୍ତ ଲାଟେଷ୍ଟ ଭିଡ଼ିଓ ମୋ ଚ୍ୟାନେଲରେ, ଦେଶୀ ଗାଁ ଟୋକା ୟୁଟ୍ୟୁବ୍ ଚ୍ୟାନେଲରେ ନିଶ୍ଚିତ ଭାବେ ପ୍ରଥମେ ପହଞ୍ଚିବ। ଆପଣମାନେ ଦେଖିପାରିବେ ମାଆଙ୍କର ଏଇ ଗଜଲକ୍ଷ୍ମୀ ମାଆଙ୍କ ପୂଜା କେମିତି ହେଉଛି, ତାର କେମିତି କାର୍ଯ୍ୟକ୍ରମ ରହିଛି। ଟୋଟାଲି ଡେର କାର୍ଯ୍ୟକ୍ରମ ବିଷୟରେ ଆପଣମାନେ ଜାଣିପାରିବେ। ଫାଷ୍ଟରୁ ଲାଷ୍ଟ ପର୍ଯ୍ୟନ୍ତ ଦେଖିବା ପାଇଁ ମୋର ଅନୁରୋଧ ଓ ବିଶ୍ୱାସ ମଧ୍ୟ। ଆପଣମାନେ ଫାଷ୍ଟରୁ ଲାଷ୍ଟ ପର୍ଯ୍ୟନ୍ତ ଦେଖିବେ ଏ ଭିଡ଼ିଓକୁ, ଲାଇକ୍ କରୁଥିବେ, ସେୟାର କରୁଥିବେ। ଆପଣମାନେ ମାଆଙ୍କ ଦୟାରୁ ବହୁତ ଭଲ ଭାବରେ ଥାଆନ୍ତୁ, ଆପଣଙ୍କ ପରିବାର ବହୁତ ଭଲ ଭାବରେ ଥାଉ, ଖୁସିରେ ରହୁଥାନ୍ତୁ ଆପଣ ସପରିବାରରେ, ଆଉ ଆପଣମାନେ ଏମିତି ମାଆଙ୍କ କରୁଣା ଲାଭ କରୁଥାନ୍ତୁ। ଆସନ୍ତୁ, ଆଜିର ଏଇ ନୂଆ ବ୍ଲଗ୍ ଷ୍ଟାର୍ଟ କରିବା। ଆଜିର ଦିନର ମାଆଙ୍କର କ'ଣ କାର୍ଯ୍ୟକ୍ରମ ରହିଛି ଆଜିର ଦିନରେ, ସବୁ ଜଣେଇବି ମୁଁ ଏ ଭିଡ଼ିଓ ମାଧ୍ୟମରେ। ଆସନ୍ତୁ ଷ୍ଟାର୍ଟ କରିବା ଆଜିର ବ୍ଲଗ୍। ଜୟ ମା ଗଜଲକ୍ଷ୍ମୀ ଦେବୀ ନମଃ। ओम जादेवी सर्वभूतेषु मातृरूपेण संस्थिता, नमो तस्मै नमो तस्मै नमो तस्मै नमो नमः। ओम ग्रामदेवतायै মা লণ্ডাবের দেবী তব চরণ জুড়ে চন্দনা পুষ্পাঞ্জলি সমর্পয়ামি নিবেদয়ামি নমো নমঃ। ओम पुण्य पुण्य एवं स्तुविकं प्राय गोब्राह्मणेभ्यः सुभरभवन्तु, राज्ञ प्रदान शान्तिर्भवन्तु। नागस्य गोत्रस्य गणेश्वर देव शर्माणं सपत्नी सहित सकल तीर्थ कारक विशिष्ट सिद्धारे महालक्ष्मी पूजा समय जदा तदा तार ग्रहण मुहूर्तम योगस्थ एकादश फलरभवन्तु, फलरभवन्तु, शुभं भवतु, शुभं भवतु, तद्भवन्तु, शुभानि निर्भवन्तु। सूर्यार्घ्य। नमस्तुते। ओम नमो भगवते तुभ्यं नमस्ते जातवेदसे मेमदग्मर्घ्यं गृह्णात्वं देवदेव नमस्तुते। ओम सर्वदिदेवाय देवादिदेवाय आदिव्याधि विनाशनम् इदं गृहण देव सर्वदेवेन सवतु। ओम नमो सूर्याय शान्ताय सर्वरोग विनाशाय। ओम अमृतफलस्तं फलं दत्त्वा प्रसिद्ध परमेश्वर एषदमर्घ्यं स्वाहा। ओम अष्टाशमातृगणभ्यो पादासन नमः। ओम अष्टाशमातृगणभ्यो पादकं नमः। शिरोस्यार्घ्यं स्वाहा। पंचामृत स्नानपयामि वौषट् शुद्ध जल स्नानपयामि दिव्या गन्धाढ्या गन्धहुतमम् आग्राहे सर्वदेवानां धूपाय प्रतिगृहीत्वां। ओम गणपति ओम अष्टाशमातृगणभ्यो एतदं पुष्पं समर्पयामि। रखिय दीप। ओम सुप्रकाश महाज्योति दीपाय सुमनपः आग्राहे सर्वदेवानां दीपाय प्रतिगृहीत्वां। ओम वज्रादि अष्टाशमातृगणभ्यो एतदं पुष्पं समर्पयामि। आचमनीयं स्वधा। ओम विकर्ण विकर्णश्चैव ताडनाभगुण्ठं धनपुत्रां संस्थिताम्। ओम धर्माय नमः, ज्ञानाय नमः, वैरागाय नमः, वैशुद्ध्याय नमः, ब्राह्मणाय नमः, महालक्ष्मी नमः। एतत् अष्टाशमातृगणभ्यो समर्पयामि। चन्दनविजं स्वाहा प्राणाय स्वाहा सौदान सौदान सर्वं सर्वं चन्दनविजं सर्वत्र माताङ्गिने मा चन्दनविजं स्वाहा। फुलधर। ओम आयुर्देजसो देहि श्रियं देहि तमेव च पुत्र। पुत्रपौत्रं च देहि मे गणनायकम्। ॐ भूर्भुवः गणपतये दुर्गापदाख्य पुष्पाणि समर्पयामि। ॐ गौरी सुवर्णदेवी सर्वपाप क्षयङ्करी सदा यज्ञं समारम्भे वरदो सुभगद भवम्। ॐ गणेश गौरी पद्मा सचिमेधा सावित्री विजया जयां देवसेना स्वरा सोधा मात्र लोकमात्र धृते दृष्टि क्षमा दृष्टि आत्मना कुलदेवतां एषा अष्टाक्षर मातृगणेभ्यो तव चरणाजले पुष्पाञ्जलि समर्पयामि निवेदयामि। नमो नमः। सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविध्यानगम्यं वन्दे विष्णुं भवहरं सर्वलोकैकनाथम्। ॐ तद्विष्णुं परमपदसा पश्यन्ति श्रायो देव्रसचकृतं श्रीविष्णवे नमः। ध्याने ध्यानपुष्पाणि समर्पयामि निवेदयामि। नमो नमः। ॐ नमो नारायणाय आवाहयामि अत्र आगच्छम्। ॐ नमो नारायणाय आसन्नमः। दुपटी दिया। ॐ नमो नारायणाय पाद्ये पादासन्नमः। ॐ नमो नारायणाय पादोदकं नमः। शिरोसे अर्घ्यं स्वाहा। पंचामृत स्नानपयामि। शुद्धजल नमस्नानपयामि। ॐ गन्धद्रद्रद्रष्टा नित्यपुष्टा करिष्यणि ईश्वरि सर्वत्रं त्वां आश्रयम्। ॐ नमो नारायणाय गन्धाय समर्पयामि। पुष्पाणि षट्। ॐ सिन्दूर। ॐ सिन्दूरे प्रधानीश्वर वादिशं पृष्ठमारुकाश्चन जपि नमनहम्। ॐ नमो नारायण ललाट सिन्दूरं समर्पयामि। ହେଲା आसन पादासन गन्ध आग्रा ए सर्वदेवानां धूपाय प्रदनो नारायण विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ तद्विष्णुं परमपदनामचन्द्राय देवराजसाख्यसेन। ॐ विष्णवे नमः। केशवं दीपं समर्पयामि। दीप। ॐ सुप्रकाश महाज्योति दीपाय सुमनहरम् आग्राहे सर्वदेवानां दीपाय प्रतिगृहीत्वामाम्। ॐ नमो नारायण विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ तद्विष्णुं परमपदनामचन्द्राय देवराजसाख्यसेन। ॐ श्री विष्णवे नमः। ॐ दीपं समर्पयामि। ॐ विचरण विचरणस्यवतारणापूर्णधर्म संस्कृताम्। ॐ धर्माय नमः ज्ञानाय नमः वैराग्य नमः शुचाय नमः ब्राह्मण नमः महालक्ष्मी नमः। ॐ नमो नारायण विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। नारायण समर्पयामि। ॐ चन्द्रविद्याप्राणाय सर्वप्राण सर्वजन सर्वजन चण्ड नैवेद्यं स्वाहा। यजन्ति देवस्थानधर्माणि प्रथमान्यसां तोहानिकं मही महिमानं सत्यन्तं तत्र पूर्वो साध्यौ सन्ति देवाम्। ॐ नानासुगन्धिपुष्पाणि यथा काले भवानि च पुष्पाञ्जलिमय दत्त्वा गृहेण परमेश्वरम्। ॐ तद्विष्णुं परं पदसा पश्यन्ति श्राय विष्णवे नमो विष्णवे तव चरणयुगचन्द्र पुष्पाञ्जलि समर्पयामि निवेदयामि। नमो नमः। नमस्कारः। ॐ नरसिंह नरनाथमुच्यते प्रालम्ब बाहु कमलायते क्षणम्। ॐ केशराय चितपादपङ्कजं नमामि विष्णु पुरुषप्रधानतम्। ॐ नमो ब्रह्मणदेवाय गोब्राह्मणहिताय च जगदिताय कृष्णाय गोविन्दाय नमो नमः। फुलं चालू। चावलं तो माडाने जाऊ। ओम आकृष्ण ओम नवग्रह पूजा। ओम कलिंगदाडिमो कुसुमं प्रभो काश्यपनमार्तण्डे मण्डलोऽत्र भवम्। ओम नवग्रहाभ्यो नमः आवाहयामि अत्र आगच्छ। ओम नवग्रहाभ्यो तव चरणायुगले ध्यान ध्यान पुष्पाणि समर्पयामि निवेदयामि निवेदयामि। नमो नमः। ओम नवग्रहाभ्यो आसन नमः। ओम नवग्रहाभ्यो पादासन नमः। ओम नवग्रहाभ्यो पादकं नमः। शिरसे अर्घ्यं स्वाहा। पंचामृत स्नापयामि। शुद्ध जल नमस्नापयामि। बंद। ओम गन्धद्रद्रष्टानितापृष्टा करिष्णिं ईश्वरि सर्वत्रं त्वामाहाभिश्रयम्। ओम नवाग्राभ्यो एषदं नमः पुष्पाणि षट् सिन्दूर। ओम सुन्दरी प्रधानेश्वर द्वादश पृष्ठमारुकाष्टनविजपिनमनम् एषदनवग्राभ्यो ललाटे सिन्दूरं समर्पयामि। ओम धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ऐश्वर्याय नमः ब्राह्मणाय नमः महालक्ष्मी नमः। ओम नवग्रहाभ्यो नैवेद्यं स्वाहा। ओम प्राणाय स्वापनाय स्वाव्यान स्वावदान स्वसमान समुखवाशं चण्डन विदर्शनं। ओम नवग्रहाभ्यो एषदं चण्डन नैवेद्यं स्वाहा। ओम। धूपाय नवग्राह्य धूपं समर्पयामि। दीप ओम सुप्रकाश महाज्योति दीपाय शिवनपहमाग्रहाय सर्वना दीपाय प्रतिगृहीत्वा ओम नवाग्रहाय इष्टं दीपं समर्पयामि। दीपदाचमयं स्वधां रखिया फुलं नमः। ओम ब्रह्म सावित्री पादोदकं नमः। शिरोसे अर्घ्यं स्वाहा। पंचामृत स्नापयामि। शुद्ध जलं स्नापयामि। ओम गंधद्रद्रद्रष्टा चंद्र ओम गंधद्रद्रद्रष्टा नित्यपृष्ठा करिषणि ईश्वरी सर्वत्रां त्वाम अहभिश्रेयम्। ओम ब्रह्म सावित्री गंध समर्पयामि सिंदूर। ओम सिंदूरे प्रधान शोभातस्यं पृष्ठमारुकाष्ठनविजपिनमनहम्। ओम ब्रह्म सावित्री ललाट सिंदूरं समर्पयामि। ओम भिक्षण विघ्नश्च विताडनाबुढं धर्मत्रां दिवससलिताम्। ओम धर्माय नमः ज्ञानाय नमः वैराग्य नमः ऐश्वर्याय नमः ब्राह्मणाय नमः महालक्ष्मी नमः। ओम आ ब्राह्मण ब्राह्मण रोज शिव हर्षवादन ओम नमो ब्रह्मणे भाग्य प्रणिता च नमो ब्राह्मण। ओम ओम नमो ब्रह्मसवित्रे समर्पयामि चन्दन विदं स्वाप्राण स्वाप्न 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 समर्थं स्वाशं चन्दन विदं ब्रह्मसवित्रे चन्दन विदं स्वाहां धूप। ओम वनस्पति सदिव्यागं बस। ओम वनस्पति सदिव्यागं धाड्यागं सर्वजना धूपाय प्रतिकृता ओम नमः सवित्रे एषतं धूपं समर्पयामि। ओम चन्दन विदं स्वाहां ओम सुप्रकाश महाज्योति दीपाय मनोहर महाग्रहाय सर्वद्वाना दीपाय प्रतिदं नमः सवित्रे दीपं समर्पयामि। एषतं दीपत्राचमन्यं स्वधां रखिदिଅ। ପୂଜା ଆରମ୍ଭ କରିବା। ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। स्वाहा। इदं नवग्रहभ्यो।